सांसि जीर्णानि यदा विहाय नवानि कृत्नाति नरोपराणि तथा शस्त्राणि नैनं दहति भावकः न चैनं क्लेदयां त्वापो न शोषयति मारुतः जातस्य पितुवो वृद्ध्यो गृहं जन्मभृतस्य च तस्मात्परिभागेते न त्वं शोचितुमर्हसि देहि नित्यं न वर्त्योऽयं देहे सर्वस्य भारतः तस्मात् सर्वाणि भूतानि न त्वं ह्यवायो न विद्यते प्रायते महतो निर्लङ्को नित्यसर्वस्थो निर्योगक्षेममात्मवान् यावानस्त उदभाने सर्वत संलुलोकके भावान् सर्वेषु वेदेषु ब्राह्मणस्य विधानतः ज्ञातकर्मणो यत्र लोको
Thank you.
तां भजामि पाशमानेताश्मशकरेषु निजेषु तेजा Yeah.
Ooh,